सृणीयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्तेरङ्गैः स्तुष्टवागुंसस्तनोभिः यसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः ॐ नमो ब्रह्मणे नमो अस्मभ्ये नमः पितृभ्ये नमो षडेभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्ति शान्ति शान्तिः ॐ तच्छम्यो रावणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिरमानुषेभ्यः वार्तं च गातुभेषजं सन्नो अस्तद्विपदे शङ्खपुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ नमो वाचे याचोदिता याचानदिता तस्यै वाचे नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो मामादृशयो मन्त्रकृतो मन्त्रपतये पराधर्माहं ऋषि मन्त्रकृतो मन्त्रपति पराधां वैश्वदेवी वाचमुद्यासुं शिवामदस्तां दुष्टां देवेभ्यः सर्ववेद्यो सर्वप्रदेभ्यो सर्वविश्वविदं जगतो सर्वचन्द्रस्य चोर्यस्य सर्वं ब्रह्मं प्रजापति बोधं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्माभिदमुपस्तरणमुपस्तरणमुपस्तरणं मे प्रजाये पशूनां भूयादुपस्तरणं महं प्रजाये पशूनां भूयासं प्राणापानो मृत्योर्मापातं प्राणापानो मामाशिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमनिष्यामि मधुमतीं स्वस्तिरमानुषेभ्यः वार्तं च गातुभेषजं सन्नो अस्तद्विपदे शङ्खपुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ नमो वाचे याचोदिता याचानदिता तस्यै वाचे नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो मामादृशयो मन्त्रकृतो मन्त्रपतये पराधर्माहं ऋषि मन्त्रकृतो मन्त्रपति पराधां वैश्वदेवी वाचमुद्यासुं शिवामदस्तां दुष्टां देवेभ्यः सर्ववेद्यो सर्वप्रदेभ्यो सर्वविश्वविदं जगतो सर्वचन्द्रस्य चोर्यस्य सर्वं ब्रह्मं प्रजापति बोधं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्माभिदमुपस्तरणमुपस्तरणमुपस्तरणं मे प्रजाये पशूनां भूयादुपस्तरणं महं प्रजाये पशूनां भूयासं प्राणापानो मृत्योर्मापातं प्राणापानो मामाशिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमनिष्यामि मधुमतीं जग के
సాయి రామ్ సాయి